श्रीगुरुभ्यो नमः। शूलं शूलाद्विनिष्कृष्य, I think none of you are ready for this. 20th. शूलं शूलाद्विनिष्कृष्य ददौ तस्यै पिनाकदृक् चक्रं च दत्तवान् कृष्णः समुत्पाद्य स्वचक्रतः शङ्खं च वरुणः शक्तिं ददौ तस्यै हुताशनः मारुतो दत्तवांश्चापं बाणपूर्णे ततेषुधि वज्रमिन्द्रः समुत्पाद्य कुलिशाधमरादिपः ददौ तस्यै सहस्राक्षो घण्टामैरावताद्गजात् कालदण्डाद्यमो दण्डं पाशं चाम्बुपतिर्ददौ प्रजापतिश्चाक्षमालां ददौ ब्रह्माकमण्डलम् समस्तरोमकूपेषु निजरश्मीन् दिवाकरः कालश्च दत्तवान् खड्गं तस्याश्चर्म च निर्मलम् क्षीरोदश्चामलं हारम् अजरे च तथाम्बरे चूडामणिं तथा दिव्यं कुण्डले कटकानि च अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वबाहुषु नूपुरौ विमलौ तद्वत् ग्रैवेयकमनुत्तमम् अङ्गुलीयकरत्नानि समस्तास्वङ्गुलीषु च विश्वकर्मा ददौ तस्यै परशुं चातिनिर्मलम् अस्त्राण्यनेकरूपाणि तथा भेद्यं च दंशनम् अम्लानपङ्कजां मालां शिरस्युरसि चापराम् अददज्जलधिस्तस्यै पङ्कजं चातिशोभनम् हिमवान् वाहनं सिंहं रत्नानि विविधानि च ददावशून्यं सुरया पानपात्रं धनाधिपः शेषश्च सर्वनागेशो महामणिविभूषितम् नागहारं ददौ तस्यै धत्ते यः पृथिवीमिमाम् अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा सम्मानिता ननादोच्चैः साट्टहासं मुहुर्मुहुः तस्यानादेन घोरेण कृत्स्नमापूरितं नभः अमायदातिमहदा प्रतिशब्दो महानभूत् चक्षुभुः सकला लोकाः समुद्राश्च चकम्पिरे चचालवसुधा चेलुः सकलाश्च महीधराः जयेति देवाश्च मुदा तामूचु सिंहवाहिनीं तुष्टुवुर्मुनयश्चैनां भक्तिनम्रात्ममूर्तयः दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यममरारयः सन्नद्धा किल सैन्यास्ते समुत्तस्तूरुदायुधाः आकिमेतदिति क्रोधाधाभाष्यमहिषासुरः अभ्यधावत तं शब्दम् अशेषैरसुरैर्वृतः स ददर्श ततो देवीं व्याप्तलोकत्रयां द्विषा पादाक्रान्त्या नदभुवं किरीटोलिखिताम्बरां क्षोभिता शेषपातालां धनुर्ज्या निस्वनेन तां दिशो भुजसहस्रेण समन्ताद्भ्याभ्य संस्थितां ततः प्रववृते युद्धं तया देव्यासुरद्विषां शस्त्रास्त्रैर्बहुधा मुक्तैरादीपितदिगन्तरं
महिषासुरसेनानिश्चक्षुराख्यो महासुरः युधे चामरश्चान्ये चतुरङ्गबलान्वितः रथनामयुधैः षड्भिरुदग्राख्यो महासुरः अयुध्यतायुधानां च सहस्रेण महाहनुः पञ्चाशद्भिश्च नियुतैरसिलो महासुरः अयुधानां शतैः षड्भिर्बाष्कलो युयुधे रणे गजवाजिसहस्रौकैरनेकैः परिवारितः वृतो रथानां कोट्या च युद्धे तस्मिन्न युध्यत बिडालाख्यायुधानां च पञ्चाशद्भिरथायुधैः. We will start today. युयुगे संयुगे तत्र रथान् रथानां परिवारितः युयुधे संयुगे तत्र रथानां परिवारितः अन्ये स च तत्रायुधशो रथनागहयैर्वृताः अन्ये च तत्रायुधशो रथनागहयैर्वृताः युयुधुः संयुगे देव्या सह तत्र महासुराः युयुधुः संयुगे देव्या सह तत्र महासुराः कोटिकोटिसहस्रैस्तु रथानां दन्तिनां तथा कोटिकोटिसहस्रैस्तु रथानां दन्तिनां तथा हयानां च वृथो युद्धे तत्र भून्महिषासुरः हयानां च वृथो युद्धे तत्र भून्महिषासुरः तोमरैर्भिन्दिपालैश्च Tomara is one ayuda, Bindipala is another ayuda. Okay. Tomarairbindipalaischa Shaktibhir Musalaisthatha
तोमरैर्भिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा तोमरैर्भिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा तोमरैर्भिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा युयुधुः संयुगे देव्या युयुधुः संयुगे देव्या युयुधुः संयुगे देव्या खड्गैः परशुपट्टिशैः खड्गैः परशुपट्टिशैः खड्गैः परशुपट्टिशैः युयुधुः संयुगे देव्या खड्गैः परशुपट्टिशैः युयुधुः संयुगे देव्या खड्गैः परशुपट्टिशैः युयुधुः संयुगे देव्या खड्गैः परशुपट्टिशैः पट्टिशै पट्टिशैः केचिच्च चिक्षुभुः शक्ति केचिच्च चिक्षुपुः शक्ति केचिच्च चिक्षुपुः शक्ति केचित् पाशांस्तथा परे केचित् पाशांस्तथा परे केचित् पाशांस्तथा परे केचिच्च चिक्षुभुः शक्ति केचित् पाशांस्तथा परे केचिच्च चिक्षुपुः शक्ति केचित् पाशांस्तथा परे केचिच्च चिक्षुपुः शक्ति केचित् पाशांस्तथा परे देवीं खड्गप्रहारैस्तु देवीं खड्गप्रहारैस्तु देवीं खड्गप्रहारैस्तु ते तां हन्तुं प्रचक्रमुः तेतां हन्तुं प्रचक्रमुः तेतां हन्तुं प्रचक्रमुः देवीं खड्गप्रहारैस्तु ते तां हन्तुं प्रचक्रमुः देवीं खड्गप्रहारैस्तु तेतां हन्तुं प्रचक्रमुः देवीं खड्गप्रहारैस्तु तेतां हन्तुं प्रचक्रमुः सापि देवी ततस्तानि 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 शस्त्राण्यस्त्राणि चण्डिका शस्त्राण्यस्त्राणि चण्डिका शस्त्राण्यस्त्राणि चण्डिका सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका सापि देवी ततस्तानि सापि देवी ततस्तानि सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका लीलयैव प्रचिच्छेद लीलयैव प्रचिच्छेद लीलयैव प्रचिच्छेद निजशस्त्रास्त्रवर्षिणी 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 लीलयैव प्रचिच्छेद निजशस्त्रास्त्रवर्षिणी लीलयैव प्रचिच्छेद निजशस्त्रास्त्रवर्षिणी लीलयैव प्रचिच्छेद निजशस्त्रास्त्रवर्षिणी अनायस्तानना देवी अनायस्तानना देवी अनायस्तानना देवी स्तूयमानासुरर्षिभिः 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 अनायस्तानना देवी स्तूयमानासुरर्षिभिः अनायस्तानना देवी स्तूयमानासुरर्षिभिः अनायस्तानना
Surashibihi. We will read this page now. Yuyude samyuge tatra rathanam parivaritah anye cha tatra yudasho rathanaga hayairvrutah yuyudus samyuge devya sah tatra mahasuraah koti koti sahasraistu rathanam dantinam tatha hayanam cha vrutho yuddhe tatra bhon mahishāsurah tomarair bindipalaischa shaktibhir musalaistatha yudus samyuge devya khadgaif parashupattishaih केचिच्च चिक्षुभुः शक्ति केचित् पाशांस्तथा परे देवीं खड्गप्रहारैस्तु ते तां हन्तुं प्रचक्रमुः सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका लीलयैव प्रचिच्चेद निजशस्त्रास्त्रवर्षिणी अनायस्तानना देवी स्तूयमाना सुरर्षिभिः मुमोचासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरी मुमोचासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरी सोऽपि क्रुद्धो दुदसठो देव्या वाहनकेसरी सोऽपि क्रुद्धो दुदसठो देव्या वाहनकेसरी चचारासुरसैन्येषु वनेष्विव हुताशनः चचरासुरसैन्येषु वनेष्विव हुताशनः वनेष्विव हुताशनः निःश्वासान् मुमुचे यांश्च युध्यमाना रणेऽम्बिका निःश्वासान् मुमुचे यांश्च युध्यमाना रणेऽम्बिका What happens when she is breathing? No, when she is breathing out, hundreds and thousands of soldiers come out of her breath. So they are all fighting with the asuras. That's all. Nisvasa mumucheyamse yudhyamana ranembika. All the soldiers, they are coming in.
ta eva sadhya sambhuta ghana shata sahasrasah Tayeva sadhya sambhuta ghana shata sahasrasah Hundreds and thousands of soldiers are coming out of her breath to fight against this. Ravi, she's alone, no? There are millions and millions we saw. So to fight against them. Yuyuduste parashubir Bindi palasi pattishaihi Yuyuduste parashubhir Bindi palasi pattishaihi Nashayanto asuraganan Devi Shaktyupabrumhita Nashayanto suraganan Devi Shaktyupabrumhita Devi Shaktyupabrumhita Avadayanta patahan Ghana shankam sthatha pare Avadayanta patahan Ghana shankasthatha pare Ghana shankam sthatha pare Mridangamscha tathaivanye Tasmin yuddha mahotsave Like when battle is little becoming dull, they will just beat the drums and make it push people to do it. That is a mahotsave, mridangams, but the yuddha mahotsav. They call it, it's not normal battle. Yuddha mahotsav, utsavam it is. Mridangamscha tathaivanye tasmin yuddha mahotsave Mridangamscha tathaivanye Tatho Devi Trishulena Gadaya Shakti Vrishtibihi Tatho Devi Trishulena Gadaya Shakti Vrishtibihi
खड्गादिभिश्च शतशो निजगानमहासुरान् खड्गादिभिश्च सदसो निजगानमहासुरान् पातयामास चैवान्यान् घण्टास्वन विमोहितान् पातयामास चैवान्यान् घण्टास्वन विमोहितान् We will read this passage. मुमोचासुरदेहेषु शस्त्रान् यस्त्राणि चेश्वरी सोऽपि क्रुद्धो दुतसठो देव्या वाहनकेसरी चचारासुरसैन्येषु वनेष्विव हुताशनः निःश्वासान्मुमुचेयांश्च युध्यमानारणेऽम्बिका तयेव सद्यः सम्भूता गणा शतसहस्रशः युयुधुस्ते परशुभिर्भिन्दिपालासि पट्टिशैः नाशयन्तोऽसुरगणान् देवी शक्त्युपबृंहिताः आवादयन्त पटगान् गणाशङ्कांस्तथा परे मृदङ्गांश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च शतशो निजगानमहासुरान् पादयामास चैवान्यान् घण्टास्वनविमोहितान् असुरान् भुवि पाशेन बद्ध्वा चान्यानकर्षयत् असुरान् भुवि पाशेन बद्ध्वा चान्यानकर्षयत् केचिद्विधा कृतास्तीक्ष्णैः केचिद्विधा कृतास्तीक्ष्णैः खड्गपातैस्तथा परे केचिद्विधा कृतास्तीक्ष्णैः खड्गपातैस्तथा परे विपोतिता निपातेन
गदया भुविशेरते विपोतिता निपातेन गदया भुविशेरते वेमुश्च केचिद् रुधिरम् drudiram केचिद् drudiram वेमुश्च केचिद् drudiram मुसल्लेन भृशं हताः वेमुश्च केचिद् रुधिरं मुसलेन भृशं हताः केचिन्न पतिता भूमौ भिन्ना शूलेन वक्षसि केचिन्न पतिता भूमौ केचिन्निपतिता भूमौ भिन्ना शूलेन वक्षसि केचिन्निपतिता that is why केचिन्निपतिता भूमौ भिन्ना शूलेन वक्षसि निरन्तरा शरौघेन कृता केचिद्रणाजिरे निरन्तरा शरौघेन कृता केचिद्रणाजिरे her arrows are continuously flowing, like it is continuously coming. That's the reason, like the soldiers, that demons who are like killed by her, that continuously, because they don't have any escape. They look like that. Nama enna solluvom shena anu karena. It is like nama mullam patrina enna solluvom English le porcupine. It is, they look like porcupines because all the arrows around them. Nirantara, it is continuously coming from her bow. Shenanukarinah pranan. That is what Shenanu, they look like porcupines. Shenanukarinah pranan. Mumuchustridashardhanaah. Tridashardhana is like demons, enemies. Tridashardhana, okay? Mumuchustridashardhanaah. Shenanukarinah pranan mumuchustridashardhanaah.
केषाञ्चित् बाह्वचिह्ना केषाञ्चित् बाहवश्चिन्ना केषाञ्चित् बाहवश्चिन्ना केषाञ्चित् बाहवचिह्ना केषाञ्चित् बाहवश्चिन्ना केषाञ्चित् बाहवश्चिन्ना Chinnash actually, Kesham Bahavas Chinnash Chinnagreevas Tatha Pare Chinnagreevas Tatha Pare Chinnagreevas Tatha Pare Kesham Chit Bahavas Chinnash Chinnagreevas Tatha Pare केषाञ्चित् बाहवश्चिन्ना चिन्नग्रीवास् तथा परे केषाञ्चित् बाहवश्चिन्ना चिन्नग्रीवास् तथा परे Shiramsi Peduranyesham शिरासि पेतुरन्येषां शिरासि पेतुरन्येषां Manisham no Panyesha Shiramsi Peduranyesha Anyesham Anye okay Anye Madhye Vidarita Shiramsi Peduranyesham शिरांसि पेतुरन्येषां Anye Madhye Vidaritaah अन्ये मध्ये विदारिताः अन्ये मध्ये विदारिताः She has with her sword long from head to toe she has made them into half. So many people have one eye, one that is what they Goram. When I explain it will be really Goram. Shiram Shipedurannesham Anye Madhye Vidarita शिरांसि पेतुरन्येषाम् अन्ये मध्ये विदारिताः शिरांसि पेतुरन्येषाम् अन्ये मध्ये विदारिताः Vichinnajangastvapare विच्छिन्नजङ्गास्वपरे विच्छिन्नजङ्गास्वपरे Petururvyamahasuraah पेतुरुर्यां महासुराः पेतुरुर्यां महासुराः Vichinnajangastvapare Petururvyamahasuraah विच्छिन्नजङ्गास्तपरे पेतुरुर्व्या महासुराः विच्छिन्नजङ्गास्त्वपरे पेतुरुर्व्या महासुराः I'm not exaggerating, they have said the next line. Eka baha, one shoulder, one eyes, one leg. Eka bahvakshi sarana. Kechid devya dvitha krutaah. Eka bahvakshi sarana. Kechid devya dvitha krutaah. Eka bahvakshi charana. Repeat it, no problem. Eka bahvakshi charana. Kechid devya dvitha krutaah. Okay. Maybe I will start with this Kabanda. Kabandayudurdevya gruhita paramayudah.
ननृदुश्चापरे तत्र युद्धे तोर्यलयाश्रिताः ननृदुश्चापरे तत्र युद्धे तोर्यलयाश्रिताः कबन्धाश्चिन्न शिरस खड्गशक्तिवृष्टिपाणयः खड्गशक्तिवृष्टिपाणयः कबन्धाश्चिन्न शिरस खड्गशक्तिवृष्टिपाणयः तिष्ठ तिष्ठेति भाषन्तो देवी मन्ये महासुराः तिष्ठ तिष्ठेति भाषन्तो देवी मन्ये महासुराः पातितैरतनागश्वैर् असुरैश्च वसुन्धरा पातितैरतनागाश्वैरसुरैश्च वसुन्धरा नाश्चैनु नास्वैर् okay पातितैरतनागाश्वैरसुरैश्च वसुन्धरा अगम्या सा भवत्तत्र यत्रा भूत्समहारणः अगम्या सा भवत्तत्र यत्रा भूत्समहारणः शोणितौघा महानद्य सद्यस्तत्र प्रसुश्रुवुः प्रसुश्रु नाशु प्रसुश्रुवुः शोणितौघा महानद्य. The blood is going like a big river there. It's river of blood. Shonitauga Mahanadya. Sadyastatra
Sadyastatra prasusruvuhu. Sadyastatra prasusruvuhu. Sadyastatra prasusruvuhu. Shonitauga mahanadya sadyastatra prasusruvuhu. Shonitauga mahanadya sadyastatra prasusruvuhu. Shonitauga mahanadya sadyastatra prasusruvuhu. Madhye chasura sainyasya. Madhye chasura sainyasya. Madhye chasura sainyasya. Varanasuravajinam. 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 Madhye chasura sainyasya Varanasuravajinam. Madhye chasura sainyasya. Varanasuravajinam. Madhye chasura sainyasya. Varanasuravajinam. Kshanena tan mahasainyam. Shanena tan mahasainyam. Shanena tan mahasainyam. Asuranam tathambika. Asuranam tathambika. Asuranam tathambika. Kshanena tan mahasainyam asuranam tathambika. Shanena tan mahasainyam. Asuranam tathambika. Shanena tan mahasainyam. Asuranam tathambika. Ninye kshayam yata vahnis. Ninye kshayam yata vanvis. Ninye kshayam yata vanvis. Trunadharu mahachayam. Trunadaru mahachayam. Trunadaru mahachayam. Like how the forest fire can destroy the forest, like that, because it doesn't take long time for fire to like destroy forest, no? Kshanena, it just happens. Fire spreads like anything. Like that, Ambika, she destroyed the entire army of Kshanena and Mahashaya. Ninye kshayam yata vahnis trunata daru mahachayam. Ninye kshayam yata vanvis. Trunadaru mahachayam. Ninye kshayam yata vanvis. Trunadaru mahachayam. We will finish the entire thing or we will read this, then we will do other one. Okay. Kabanda yuyudhurdevya gruhita paramayudaha nanrudushchapare tatra yuddhe turyanaya shrutaha kabandashchinna shirasa khadgashatrushtipanayah Tishta tishteti bhashanto devi manye mahasuraha patitairata nagashvair asuraischa vasundara agamya sabhavastatra yatra bhotsamaharanaha Shonidauga mahanadhyas sadyastatra prasusruvuhu madhye chasura sainyasya varanasuravajinam kshanena tan mahasainyam asurana tathambika ninye kshayam yata vahnis trunadaru mahachayam. Sacha simho mahanadam. Sacha simho mahanadam. Sacha simho mahanadam. Utsrujan dutakesarah. Utsrujan dutakesarah. What happens? His mane, no? He keeps shaking its mane. Dudakeshara is shaking his mane and he walks through to see whether anyone is alive or not. That is what.
such a simho maha, with roar, mahanada, it is roaringly, he shakes his mane and then walks through, stalking through the dead army to see whether anybody's breath is still alive, so he can kill. It is really like, gory details of a battle. Such a simho mahanada mutsrujan dutakesaraha. Duta Kesara. Duta Kesara is his mane. Duta Kesara is the Kesari means lion. Duta Kesara is lion's mane. Mutsrujan is shaking the thing with roaring. Mahanada Mutsrujan with roaring and shaking the mane. Such a simho mahanada mutsrujan duta kesarah. Tat such a simho mahanada mutsrujan duta kesarah. See, either you have to say mahanada mutsrujan. Aha, naido mahanada mutsrujan. Duta kesarah. Mahanada mutsrujan duta kesarah. Okay? Such Kesara, Duta Kesara. Duta Kesara is one word. Mutsrujan is one other word. Mahanada is another word. 3 words combined together. Okay. Such a simho mahanada mutsrujan duta kesarah. Sharirebhyo mararinam asu niva vichinvati. He's seeing whether the dead people there is some breath or not. He's going and checking. Sharirebhyo mararinam asu niva vichinvati. Devya Ganeshcha Taistatra. Krutam Yuddham Mahasuraihi. So Devya Ganam fought with the Mahasura this way. They are concluding part of this. Devya Ganeshcha Taistatra Krutam Yuddham Mahasuraihi. Yataisham tutushurdeva. Pushpa vrishti mucho divi. Yataisham tutushurdeva. Pushpa vrishti mucho divi. Om iti. Okay. Om iti Sri Markandeya Purane Savarnike Manvantare Devi Mahatmye
महिषासुरसैन्यवधो नाम द्वितीयोऽध्यायः. We will repeat what we learned today. Ready? युयुगे संयुगे तत्र रथानां परिवारितः अन्ये च तत्रायुधशो रथनागहयैर्वृताः युयुधुः संयुगे देव्या सह तत्र महासुराः कोटिकोटिसहस्रैस्तु रथानां दन्तिनां तथा हयानां च वृतो युद्धे तत्राभून्महिषासुरः तोमरैर्बिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा युयुधुः संयुगे देव्या खड्गैः परशुपट्टिशैः केचिच्च चिक्षुभुः शक्ति केचित् पाशांस्तथा परे देवीं खड्गप्रहारैस्तु ते तां हन्तुं प्रचक्रमुः सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका लीलयैव प्रचिच्चेद निजशस्त्रास्त्रवर्षिणी अनायस्तानना देवी स्तूयमानासुरर्षिभिः मुमोचासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरी सोऽपि क्रुद्धोदुतसटो देव्या वाहनकेसरी चचारासुरसैन्येषु वनेष्विव हुताशनः निःश्वासान्मुमुचेयांश्च युध्यमानारणेऽम्बिका तयेव सद्य सम्भूता घनाशतसहस्रशः युयुधुस्ते परशुभिर्भिन्दिपालासि पट्टिशैः नाशयन्तोऽसुरगणान् देवी शक्त्युपबृंहिताः आवादयन्त पटकान् घनाशङ्कांस्तथा परे मृदङ्गांश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च सदशो निजगानमहासुरान् पातयामास चैवान्यान् घण्टास्वनविमोहितान् असुरान् भुविपाशेन बद्ध्वा चान्यानकर्षयत् केचिद्विधा कृतास्तीक्ष्णै खड्गपातैस्तथा परे विपोतिता निपातेन गदया भुविशेरते वेमुश्च केचिद्रुधिरम् मुसलेन भृशं हताः केचिन्निपतिता भूमौ भिन्ना शूलेन वक्षसि निरन्तरा शरौगेन कृता केचिद्रणाजिरे शेनानुकारिणः प्राणान् मुमुचुस्त्रिदशार्धनाः केषाञ्चित् बाह्वचिह्नाश्चिह्नग्रीवास्तथा परे शिरांसि पेदुरन्येषामन्ये मध्ये विदारिताः विच्छिन्नजङ्गास्त्वपरे पेतुरुर्व्यामहासुराः एकबाह्वक्षिचरणा केचिद्देव्या धृता कृताः चिन्नेऽपि चान्ये शिरसि पतिताः पुनरुत्थिताः कबन्धायुयुधुर्देव्या गृहीतपरमायुधाः ननृदुश्चापरे तत्र
युद्धे तोर्यलया श्रुताः कबन्धाश्चिन्न शिरसः खड्गशत्रुष्टिपाणयः तिष्ठ तिष्ठेति भाषन्तो देवी मन्ये महासुराः पातितैरतनागाश्वैरसुरैश्च वसुन्धरा अगम्या सा भवत्तत्र यत्रा भूत्समहारणः शोणीतौगा महानद्य सद्यस्तत्र प्रसुस्रुवुः मध्ये चाशुरसैन्यस्य वारणासुरवाजिनाम् क्षणेन तन्महासैन्यम् असुराणाम् तथाम्बिका निन्ये क्षयम् यथा वह्निस्तृणधारुमहाचयम् स च सिंहो महानादमुत्सृजन्दुतकेसरः शरीरेभ्यो मरारीणामसूनिव विचिन्वति देव्या गणैश्च तैस्तत्र कृतम् युद्धम् महासुरैः यतैषाम् तुतुषुर्देवाः पुष्पवृष्टिमुचो दिवि। ॐ इति श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये महिषासुर सैन्यवधो नाम द्वितीयोऽध्यायः। गुरुभ्यो